ॐ महाशास्त्रे नमः ॐ महादेवाय नमः ॐ महादेवसुताय नमः ॐ अव्ययाय नमः ॐ लोककर्त्रे नमः ॐ लोकवर्त्रे नमः ॐ लोकहर्त्रे नमः ॐ परात्पराय नमः ॐ त्रिलोकरक्षगाय नमः ॐ धन्विने नमः ॐ तपस्विने नमः ॐ बोधसैनिकाय नमः ॐ मन्द्रवेदिने नमः ॐ महावेदिने नमः ॐ मारुदाय नमः ॐ जगदीश्वराय नमः ॐ लोगाध्यक्षाय नमः ॐ अग्रण्ये नमः ॐ श्रीमदे नमः ॐ अप्रमेयपराक्रमाय नमः ॐ सिंहारूाय नमः ॐ गजारूढाय नमः ॐ हयारूढाय नमः ॐ महेश्वराय नमः ॐ नास्त्रधराय नमः ॐ अनघाय नमः ॐ नानाविद्याविशारदाय नमः ॐ नापदराय नमः ॐ वीराय नमः ॐ नाप्राणिनिषेविदाय नमः ॐ भूदेशाय नमः दाय नमः ॐ वृत्याय नमः ॐ भुजङ्गाभरणोज्ज्वलाय नमः ॐ इक्षुदन्विने नमः ॐ पुष्पबाणाय नमः ॐ महारूपाय नमः ॐ महाप्रभवे नमः ॐ मायादेवीसुधाय नमः ॐ मान्याय नमः ॐ महनीयाय नमः ॐ महागुणाय नमः ॐ महाशैवाय नमः ॐ महारुद्राय नमः ॐ वैष्णवाय नमः ॐ विष्णुपूजकाय नमः ॐ विघ्नेशाय नमः ॐ ीरभद्रेशाय नमः ॐ भैरवाय नमः ॐ षण्मुखप्रियाय नमः ॐ मेरुशिङ्गसमासीनाय नमः ॐ मुनिसङ्गनिषेविदाय नमः ॐ वेदाय नमः ॐ भद्राय नमः ॐ जगन्नाथाय नमः ॐ गणनादाय नमः ॐ गणेश्वराय नमः ॐ महायोगिने नमः ॐ महामायिने नमः ॐ महाज्ञानिने नमः ॐ महास्थिराय नमः ॐ वेदशास्त्रे नमः ॐ भूतशास्त्रे नमः ॐ भीमहासपराक्रमाय नमः ॐ नागहाराय नमः ॐ नागकेशाय नमः ॐ व्योमकेशाय नमः ॐ सनातनाय नमः ॐ सगुणाय नमः ॐ निर्गुणाय नमः ॐ नित्याय नमः नित्यतृप्ताय नमः ॐ निराश्रयाय नमः ॐ लोगाश्रयाय नमः ॐ गणाधीशाय नमः ॐ चतुष्षष्टिकलामयाय नमः ॐ मृगयजुसाम अधर्वात्मने नमः ॐ अल्लगासुरभञ्जनाय नमः ॐ त्रिमूर्तये नमः ॐ दैत्यमदनाय नमः ॐ प्रहृदये नमः ॐ पुरुषोत्तमाय नमः ॐ कालाज्ञानिने नमः ॐ महाज्ञानिने नमः ॐ कामदाय नमः ॐ कमलेक्षणाय नमः ॐ कल्पवृक्षाय नमः ॐ महावृक्षाय नमः ॐ विद्यावृक्षाय नमः ॐ विभूदिदाय नमः ॐ संसारतापविच्छेत्रे नमः ॐ पशुलोगभयङ्कराय नमः ॐ रोगहन्द्रे नमः ॐ प्राणदात्रे नमः ॐ परगर्भविभञ्जनाय नमः ॐ सर्वशास्त्रार्थतत्त्वज्ञाय नमः ॐ नीतिमदे नमः ॐ पापञ्चनाय नमः ॐ पुष्कलापूर्णासंयुक्ताय नमः ॐ परमात्मने नमः ॐ सदां गदये नमः ॐ आनन्दादित्यसङ्घाषाय नमः ॐ सुब्रह्मण्यानुजाय नमः ॐ बलिने नमः ॐ भक्तानुकम्बिने नमः ॐ देवेशाय नमः ॐ भगवते नमः ॐ भक्तवल्सलाय नमः